स्तंभोधराय एकदंताय विघ्नविनाशने शूरदाय श्री रथमूर्तये नमो नमः। श्री रथिवाय स्वामी देवताय नमः। चक्रयास्नपयामि ओम या प्रणीर्या ओम या प्रणीर्या बला पुष्पायाश्च पुष्पणीः बृहस्पति प्रसूता स्थानो मुञ्चन्त्वगुंहसः। या प्रणीर्या बला पुष्पायाश्च पुष्पणीः बृहस्पति प्रसूता स्थानो मुञ्चन्त्वगुंहसः। श्री प्रसिद्धिविनायक स्वामी देवताय नमः। इति फलोदकेन स्नपयामि। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्तंभोधराय एकदंताय विघ्नविनाशिने शिवशदाय श्रीव्रतमूर्तये नमो नमः। फलोदकेन स्नपयामि ततः शुद्धोदकम् आपोहिष्ठामयोपवस्थानमूर्धेददातना महेरणातिरक्षते योगस्यपदमोहरस्तस्य भाजे तेनः सतीरममातरः तस्मारङ्गामामभो यश्चक्षया जन्मथा आपो जनयथा जनाः। ॐ शुम्भवे नमः। ॐ नमो भगवते रुद्राय। ओम शांति शांति शांति। ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अतं वदिष्यामि सत्यं वदिष्यामि तन्मावतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचारमवशिष्यम् अवपश्चात्तादो अवपरस्थादो अवोत्तरात्तादो अवदक्षिणात्तादो अवचोद्धात्तादो अवधरात्तादो सर्वतो मां पाहि पाहि समन्तां त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्तत्वो जायते सर्वं जगदन्तस्त्वस्तिष्ठति सर्वं जगदन्तजलयमेष्यते सर्वं जगत्प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्रयात्मकः वां योगिनो ध्यायन्ति नित्यं त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूत्वपश्वरो अनादीं पूर्वमुच्चार्या वर्णादीं निरन्तरम् अनुस्वारप्रतरः अध्येन्दुलसितं तारेण रुद्धं एतत्समनुष्यरूपं चकारपूर्वरूपम् अकारमध्यमरूपं सिन्दुरोत्तररूपं नाथः संधानं संहिता सिद्धिः सैषा गणेशी विद्या गणकऋषिः गायत्रे छन्दः। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं त्रिप्राणं मोचयध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासुहं रक्तगन्धानुयुक्तान्तं रक्तपुष्पैः सुपूजितम् एवं ध्यायन्ति नित्यं योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्तंभोधराय एकदन्ताय विघ्नविनाशिने व्रतमूर्तये नमो नमः। भद्रं ददातु। ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अतं वदिष्यामि सत्यं वदिष्यामि तन्माभवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवश्रोतारम् अवधातारम् अवस्थातारम् अवानुचानमवशिष्यम् अवपश्चात्तादो अवपुरस्थादो अवोत्तरात्तादो अवदोद्धात्तादो अवदक्षिणात्तादो अवतो माम् अवतु वक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् नमो व्रातपतये नमो नमः। अवतु मामवतारं श्रोतारं अवधातारं अवानुचानमवशिष्यम् अवपश्चात्तादो अवपुरस्थादो अवोत्तरात्तादो अवचोद्धात्तादो अवदक्षिणात्तादो त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्तत्वो जायते सर्वं जगदन्तजलयमेष्यति सर्वं जगत्प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि
त्रयाधीनः त्वं कालत्रयाधीनः त्वं मूलाधारासुतोनित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वमिन्द्रस्त्वं ब्रह्मा भूर्भुवश्वरो अनादीं पूर्वमुच्चार्या वर्णादीन्द्रनन्तरम् अनुस्तारप्रतरः अर्थेन्द्ररहितं तारेण रुद्धम् एतत् मनुष्यरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् हिन्दुरुत्तररूपम् नाथः सन्धानम् संहिता हन्दिः वैशाखनीशी विद्या कनकगृहे गायत्री स्कन्दः ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् भद्रं ददातु ॐ भद्र ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यस्त्रीश्चिन्तः ॐ गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं प्रधारणं पदं जवरं हस्तेन मुद्राणमोषगध्वजं रक्तं लम्बोदरं स्वल्पकन्नकं रक्तमाधुतं रक्तगन्धानुक्ताङ्गं रक्तपुष्पे शुभोदितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतकार्यं कृते कृपास्वरम् एवं ध्यायन्ति यो नित्यं जयो योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रबुद्धपतये नमः लम्बोदराय एकदन्ताय विघ्नविनाशने शब्दाय श्रीव्रतमूर्तये नमो नमः भद्रं कन्ये मृणयाम देवाः।